श्री दुर्गाय नमः। ओम अस्य श्री प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छंद नंदाशक्ति रक्तदंतिका बीजम अग्निस्तत्वम ऋग्वेद स्वरूपम श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोग ध्यानम। ओम खड्गं चक्रगदे सुताप परिघां तुळंगुसुंडी स्थिरा शंखं चंदती करे श्रीनयना सर्वांगभूतावुतां नीलासमद्युतिमास्यपादरसकां सेवे महाकालिकां जामोस्तोदुशोभितहरौ कमलोजो हन्तुं मधुं कैटभम्। ओम नमश्चंडिकाय। ओम ऐं मार्कण्डेय उवाच सावर्णी सूर्यतनयो जो मनु कथ्यतेष्टमः निशामयो तदुत्पत्तिं विस्तराद् वदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवे सुरचिषेन्तरे पूर्वं चैत्रवंशसमुद्भव सुरथ नाम राजाभूत् समस्ते कीर्तिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि बहुरसान् बभूव शत्रवो भूपा कुलाविध्वंसिनस्तथा तस्य तैरभवेत् युद्ध मतिप्रबलदण्डिनः न्यूनैरपि स तेजुर्धे कुलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैः बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशबलं चापहृतं तत्रापि स्वपुरे ततो मृगयाव्याजेन ऋतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममुद्राखिद् द्विजवर्जस्य मेधसः प्रशान्त स्वपदाकीर्ण मुनिशिष्योपशोभितं तस्थो कञ्चित् सकालं च मुनिनां जनसत्कृतः इतश्च विचरन् तस्मिन् मुनिवराश्रमे स्वचिन्तय तदा तत्र मम त्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृतैस्तरसद्भृतैः धर्मतः पाल्यते न वा न जाने स्वप्रधानो मे सुरहस्ति सदा मदः मम वैरिवसञ्जातः तान् भोगानुपलप्स्यते जे ममानुगता नित्यं प्रधानो मे सुरहस्ति सदा मद मम वैरिवसञ्जात तान् भोगानुपलप्स्यते जे ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्ति ध्रुवं त्यज्य कुर्वन्त्यन्यमयि वृथाम् असम्यग्व्यवश्लेषैः कुर्वद्भिः सततं वयं सञ्चितः सति दुःखेन कयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैषमेकं ददर्श सः सपृष्टस्तेन कस्तोभ हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच हतं वैश्य प्रश्रयावनुतो नृपं वैश्य उवाच समाधिर्नाम वैश्वः मुत्पन्नो धनिनां कुले पुत्रधारे निरस्तश्च धनलोभादुसाधुभिः वीनश्च धनैर्धारैः पुत्रे धाराय मे धनं मनमभ्यागतो दुःखी निरस्तसप्तबन्धुभिः स्वं न विद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च धारणं चात्र संस्थितः किन्तु किन्नु देशा गृहे क्षेम मक्षेम किन्नु साम्प्रतं कथं ते किन्नु सद्वृता दुर्वृताः किन्नु मे सुताः राजवाच जैर्निरंस्तभवाङ्लुब्धैः पुत्रधारादिविर्धनैः तेषु किं भवतः स्नेहः मनुबध्नाति मानसं वैशोमा उवाच एवमेतज्जथा प्राह भवान् स्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः जैः सन्त्यज्य पितृस्नेह धनलुब्धैः निराकृतः पतिस्वजनहार्दिं च हार्दितेष्वेव मे मनः किमेतन्नभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्त विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दुर्मनश्च च जायते करोमि किं जन्म मनस्तेषु प्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तु सहितो विप्र तं मुनिसमुपस्थितौ समाधिर्नामवैश्योऽसौ स पार्थिवसत्तमः कृत्वा तु यथा न्यायो यथारं तेन संविदम् उपविष्टो कथा कश्चित् चक्रतु वैश्यपार्थिवौ राजवाच भगवस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत्
दुःखाय जन्मे मनसः सुचित्ताय तदां विना मम त्वगतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रै धारे भृते तथोचितः स्वजनेन च संत्यक्तः स्त्रीजुहार्दि तथाप्यति एवमेष तथा हंस दप्यत्यन्तदुःखितो दृष्टदोषे विषये मम त्वाकृष्टमानसो तत्किमे तत्महाभाग जन्मो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकानन्दस्य मूढता ऋषिर्वाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग जाति चैव पृथक् पृथक् दिवान्धाः प्राणिनः केचित् रात्राबन्धा तथा परे केचित् दिवा तथा रात्रौ प्राणिनः तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यो किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यतेषां नृपक्षिणां मनुष्याणां च यतेषां तुल्यमन्यो तथो भयो ज्ञाने विशति पश्येतान् पतङ्गाञ्चावचञ्चुषु कणमुख्याद्रुतान् मोहात् पीड्यमाननपि क्षुधा मानुषा मनुज व्याघ्र सविलासा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसार स्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चेषा तया सम्मोहते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगदेतच्चराचरं शेषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्ति हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजवाच भगवन् का सा देवी महामायेति जाङ्गवान् ब्रवीति कथमुत्पन्ना सा कर्माशश्च किं द्विज तत्प्रभावा च सा देवी तत्स्वरूपा तदुद्भवा तत्सर्वश्रोतुमिच्छामि ततो ब्रह्म विदाम्बर ऋषिरुवाच नित्येव सा जगन्मूर्ति स्तया सर्वमिदं ततं तथापि तत्समुत्पत्ति बहुधा श्रुतां मम देवानां कार्यसिद्ध्यर्थ माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापि विधीयते योगनिद्रा यदा विष्णु जगत्ये कारणविकृते आस्तिर्य शेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलद्भूतौ हन्तुं ब्रह्माणमुद्योतौ सनाविकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावो योगनिद्रान्ता मेकाग्रहृदये स्थितः विबोधनार्थाय हरे हरिनेत्रकृतालयां विश्वेश्वरी जगधात्रीं स्थितिसंहारकारिणीं निद्रां भगवती विष्णु रतुलां तदसः प्रभु श्रीब्रह्मवाच त्वं स्वाहा त्वं सदा त्वं इव षट्कारः स्वरात्मिका सुधा त्वमेक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या जानुचार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रि मोहरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरीस्त्वं त्रिस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिघायुधा सौम्या सौम्यतराशेष सौम्येव स्तुतिसुन्दरी परा पराण परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सद्सद्वाक्यात्मिके तस्य सर्वस्य जा शक्तिः सात्तो किं स्तूयसे तदा जया त्वया जगत्स्रष्टा जगत्पात्यतिजो जगत् स्वविनिद्रावसन्नितः कस्त्वां स्तुतुमिहेश्वरः विष्णु शरीरग्रहण महमीशान एव च कारितास्ते जतो तस्त्वां कः स्तुतुं शक्तिमान् भवेत् सा तुमित्तं प्रभावैः सौरुदायै देवी संस्तुता मोहेत्तौ दुरादर्शा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु
बोधश्च क्रियतामस्य हन्तुमेतो महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णुः प्रबोधनार्थाय निहन्तु मधुकैटभौ नेत्रास्य नासिका बाहु हृदये भो ततो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उतस्थौ जगन्नाथ स्था मुक्तो जनार्दन एकार्णवे शयना ततः स ददृशे च द्वौ मधुकैटभौ दुरात्मना मतिवीर्य विक्रमो क्रोधरक्ते कणावत्तु ब्रह्माणं जनितोद्यमो समुत्थाय ततस्ताभ्यां जुजुदे भगवान् हरिः पंचवर्षसहस्राणि बाहुप्रहारणो विभुः तावप्यति बलोन्मत्तो महामाया विमोहितो उगतवन्तो वरस्मत्तो प्रियतामिति केशवम् श्रीभगवानुवाच भवेता मध्यमे तुष्टौ मम बद्ध्या उहावपि किमन्येन वरेणात्र एतावद्धीकृतं मम भृतं मम ऋषिरुवाच वाञ्छिताभ्यामिति तदा सर्वमापुमयं जगत् विलोक्य ताभ्यां गदितो भगवान् कमलेक्षणः आवाञ्जहिनजत्रोर्वि सलिलेन परिप्लुता ऋषिर्वाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जगेन शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्माणि संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ मार्कण्डपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीजगदम्बार्पणमस्तु। ओम अस्य श्रीमध्यमचरित्रस्य विष्णुऋषि श्रीमहालक्ष्मीर्देवता उष्णिकछन्द शाकम्भरीशक्ति दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थे मध्यमचरित्रजपे विनियोगः ध्यानम्। ओम अभ्यस्रगपरशृङ्गदेशु कुलिशं पद्मं धनुं स्तुण्डिकं दण्डं शक्तिमसिंहधर्मजलं घण्टासुराभाजनं शूलं पादसुदर्शने च तदतिं हस्तैः प्रसन्नाननं सेवे शैरीपमर्दिनीभ्यं महालक्ष्मीं सरोजसिताम्। ओम ह्रीं ऋषिरुवाच देवासुरमबुद्धयुद्धं पूर्वमब्धशतं पुरा महिषेसुराणामधिपे देवानं च पुरन्दरे तत्रासुरैर्महावीर्यै देवसैन्यपराजितं जित्वा च सबलान् देवा निन्दन्गुन्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गदास्तत्र तत्रे स गरुडध्वजौ यथावृतं तयोस्तद्वन् महिषासुरचेष्टितं त्रयसा कथयामासु देवाभिभवैस्तरं सूर्येन्द्राग्निनीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांश सोमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वमरादिविचेष्टितं शरणं प्रपन्ना स्मो वधस्तस्य विचिन्त्यताम् इदं निशम्य देवानां वचांसि मधुसूदन चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननु ततोति कोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेज तश्चक्य समगच्छत अतीव तेजसः कुटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तदभुन्नारी व्याप्तलोकत्रयं तिषा जदभूश्चाम्बवस्तेजस्तेना जात तन्मुखं जाम्येन चावन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्जुग्मं मध्यं चन्द्रेण चाववत् वारुणेन च जङ्घरो नितम्ब तेजसा भुव ब्रह्मण तेजसा पादौ तदङ्गुल्यो अर्कतेजसा वसूनां च कराङ्गुल्य कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्रजापत्येन तेजसा नयन तृतीयं यज्ञे तथा पावक तेजसा भ्रुवौ च सन्धयोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवो तेजसां शिवा ततः समस्तदेवानां तेजराशि समुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्ण
समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्ति ददौ तस्यै हुतासनः मारुतो दत्तवान् शापं बाणपूर्णे तथेषुधि वज्रमिन्द्रं समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राख्यो घण्टामैरावदात् गजात् कालदण्ड जमोदण्ड पाशं चाम्बूपतिर्ददौ प्रजापतिश्चाख्यमाला ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्ग तस्य चर्म च निर्मलं हिरोदश्यामलं हार मजरे च तथाम्बरे चूडामणि तथा दिव्यं कर्कटके कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरौ विमलौ तद्वद् ग्रीवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तासुङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राणि अनेकरूपाणि तथा वेद्यं च दंशनम् अम्लान् पङ्कजाङ्माला शिरस्यूरसि चापरान् अदध जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंह रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रधनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै दत्तेजः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भुजनैरायुधैस्तथा सम्मानिताननागच्छै साट्टहासमुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापरितं नभ अमायतादिमहता प्रतिशब्दमहानभूत् चुक्षुः सकलालोकाः समुद्राश्च च गम्भीरे जजाळ वसुधा चेळुः सकलाश्च महीधराः जयति देवाश्च मुदा तामुचु सिंहवाहिनीं तुष्टुः मुनश्चैनं भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तसंख्योद त्रैलोक्यमरारयः सन्नदाखिलसन्न्यास्ते समुतस्तु हृदायुधाः किमेतदिति क्रोधा दावास्य महिषासुरः अव्यधावत तं शब्द मशेषैरसुरैर्वृतः स ददर्श ततो देवी व्याप्तलोकत्रयान्ति सा पादाक्रान्त्यानत भुवं कीटो लिखिताम्बरां कवितासपाताळां धनुर्जानीश्वरेण ताम् दिशभुज सहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रभो ब्रूते युद्धं तया देव्या सुरद्दिशां शस्त्रास्त्रै बहुधा मुग्धे राधिपीतदिगन्तरां महिषासुरसेनानि चिक्कुराख्यो महासुरः युधे सामरश्चान्ये चतुरङ्गवलान्वितः रथानामयुतैः षड्वी रुद्राख्यो महासुरः अयुध्यातायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैः रशिरोमा महासुरः अयुधानां शतैः षड्वी भास्करो जुजुधे रणे गजवाजी सहस्रो घोर नेकैः परिवारितः द्रुतो रथानां कोट्यां च युद्धे तस्मिन् युध्यत विडाख्योयुतानां च पञ्चाशद्भिरथायुतैः युद्धे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र युतसो रथनागभैर्वृता जुजुधु संयुगे देव्या स तत्र महासुरा कोटि सहस्रैस्तु रथानां दन्तिनां तथा भयानां च वृतो युद्धे तत्राभुन्महिषासुरः तुमरिर्बिन्दिपालैश्च शक्तिभिः मुसलैस्तथा जुजुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवी खड्गप्रहारैस्तु तथाङ्गन्तु प्रचक्रमुः सापि देवी ततस्तानि शस्त्राणि अस्त्राणि चण्डिका इळैव प्रतिच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानुना देवी स्तूयमाना सुरशिभिः मुमचासुरदेषु शस्त्राणि अस्त्राणि चेश्वरी सोऽपि क्रुद्धधूतशठो देव्या वाहनकेसरी चचारसुरसन्न्येषु वनेष्वपि हुतासनः निःश्वासान् मुमुचेजाश्च युद्धमानारणेऽम्बिका त एव सद्य सम्भूता गणाः शतसहस्रशः जुजुस्ते परशुभिः निन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तपट्टहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिपुष्टिभिः खड्गादिभिः शतशो निजगान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भूयिपाशेन बद्ध्वा चान्यान् कर्षयत्
केचिद्विधा कृतास्तीक्ष्णे खड्गपातैस्तथा परे विपोथिता निपातेन गदया भविष्येरते भेमुश्च केचिद्रुधिरं मुसलेन मृषङ्गताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा सरोघेन कृता केचिद्रणाजिरे स्वनानुकारिणः प्राणान् मुमुचु स्त्रीदशार्दनाः केषाञ्चित् बाहुवच्छिन्ना छिन्नग्रीवा तथा परे शिरांसि पेतुरन्येषा मन्यमध्ये विदारिताः विच्छिन्नजङ्घास्तु परे पेतुरुभ्या महासुरा एकबाहो खिचरिणाः केचिद्देव्यादिधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा युद्धुर्देव्या गृहीत परमायुधा अनुर्दुःसापरे तत्र युद्धे दुर्जयाश्रिताः कबन्धा छिन्नशिरसः खड्गसत्कृष्टिबाणयोः तिष्ठतिष्ठेति भासन्तो दिवि मन्ये महासुराः पातिदैरथ नागासुर सुरैश्च वसुन्धरा अगम्या सार्ववस्तत्र जत्राभूत्स महारण रण शनिदोघामानद्य सद्यस्तत्र प्रशुश्रुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनं क्षणेन तत्महासैन्य मसुराणां तथाम्बिका निन्येख्य यथा वह्नि तृणदारो महाजयं हतसिंह महानाद नुसृजन् द्रुतकेसरः शरीरेभ्यो मरारिणा मसूनिव विचिन्वति देव्या गणैस्तैस्तत्र कृतं युद्धमहासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचे देवी ॐ मार्कण्डपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीजगदम्बार्पणमस्तु। ध्यानम् ॐ उद्यतभानुसहस्रकान्ति कौमां मरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधराञ्जववटीं विद्यामविधिं वरं हस्तावेदहतिं त्रिनेत्र विलसद्वक्त्रा रवीन्द्रश्रियं देवीं बद्धइमां सुरत्नमुकुटं वन्दे रवीन्द्रस्थिताम्। ओम ऋषिरुवाच नियन्यमान तत्सन्न्यमवलोक्य महासुरः सेनानी चिक्षुरः कोपाद् जजोजुद्धुमथाम्बिकां स्वदेवी सरवर्षेण ववर्ष समरेशुरः तथा मेरुगिरेः शृङ्गं त्वयवर्षेण त्वयोदः तस्य चित्वा ततो देवी लीलयेव शरदकरान् जगान दुर्गान् वाणी जन्तारं च वाजिनां चिच्चेद च धनुः सद्यो दुर्जाति संरुच्छिदम् विव्याध चैव गात्रेषु छिन्नधन्वा नमासु यैः सचिन्नधन्वा विरथो हताश्वः हतसारथिः अव्यधावत तां देवी खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सभ्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाळ नृपनन्दन ततो जग्राह शूलं स गोपादारुणलोचन शिक्षेप च ततस्तस्तु भद्रकाल्या महासुरः जाज्वल्यमान तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतत्शूल देवी शूलममुञ्चत तत्शूल सतधातेन नितं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपदौ आजगाम गजारूढ सामरस्त्रीदशार्दनः सोऽपि जगति मुमोचात देव्यास्तामम्बिका द्रुतं हुङ्कारव्यतां भूमौ पातयामास निष्प्रभां भग्नाशक्ति निपतिता दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं वाणीस्तदपि साच्छिन्नत् ततः सिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन जुजुधे तेनोच्चैस्त्रीदशारिणा युद्धमानो ततस्तौतु तस्मान्नागामहि गतौ जुजुधातेति संरवधौ प्रहारे अतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिर सामरस्य पृथक् कृतम् उदगश्च रणे देव्या शिरावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव कराळश्च निपातितः देवी क्रुद्धा गदापाते सचूर्णयामास चोद्धतं
भास्करं बिन्दिपाळेन पाणिस्ताम्र तदान्धकम् उग्रास्य मुग्रवीर्यं च तथैव च महाहनुं दिन्नता च त्रिशूलेन जघान परमेश्वरी बिडाळशासिना कायात् पातयामास वै शिरः दुर्धर चेभौ शरैनिन्ये जमक्षयम् एवं संख्यमाने तु सुसन्नि महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चितुण्डप्रहारेण कुरोक्षपैस्तथा परान् लाङ्गुळ ताडितान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरा नादेन ब्राह्मणेन च निःश्वासपवनेनान्यान् पादयामास भूतले निपात्य प्रथमानिकमव्यधावत सोऽसुरः सिंहहन्तु महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः कुरपूर्णमयितळः शृङ्गाभ्यां पर्वतानुच्चा चिक्षेप च ननाद च वेगभ्रमणविखुर्ना महितस्य वसिर्जत लाङ्गुळेन हतशाब्दी प्लावयामास सर्वतः द्रुतशृङ्गविभिन्नाश्च खण्डं खण्डं जजुर्घनाः श्वासनिरास्ताः शतसो निपतु नवसोचलाः इति क्रोधसमात्मात् मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदा करोत् सा कृत्वा तस्य वै पाशं तं बबन्ध महासुरं तत्याज महिषं रूप सुविबद्धो महामृते ततः सिंहो भवत् सद्यो जावत् तस्याम्बिका शिरः छिन्नति तावत् पुरुषः खड्गपाणिर्दृश्यत ततः एवासु पुरुषं देवी चिच्छेद सायकैः तं खड्गचर्मणा सार्ध ततः सोऽभून्महागजः करेण च महासिंह तञ्चकर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षवयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं बभू पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् शासतान् प्रहितास्तेन चूर्णयन्ति शरत्करैः उवाच तं मदोद्धूत मुखरागां कुलाक्षरम् देव्युवाच गर्ज गर्ज खण्डूढ मधुतावत् पिबाम्यहं मयि त्वयि हतेत्रैव गर्जिष्यन्त्यासु देवता ऋषिर्वाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैन मताडयत् ततः सोऽपि पदाक्रान्त स्तया निजमुखान्ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युद्धमानो महासुरः तया महासिना देव्या शिरचित्वा निपातितः ततो हा कृतं सर्व दैत्यसैन्यनाशतत् प्रहर्षं च परं जग्मु सकला देवतागणाः तुष्टुभुस्तां सुरां देवीं सह दिव्यैर्महर्षिभिः जगुगन्धर्वपतयो ननृतु चाप्सरो गणाः ॐ मार्कण्डपुराणे सावन्निके मन्वन्तरी देवी महात्म्ये श्रीजगदम्बार्पणमस्तु। ध्यानम् ओंकाराभाभ्रं कटाक्षैर्विपुलबलधां मौलिवध्यन्दुरेखं शङ्खं चक्रं कृपाणं त्रिशुकमपि करैरुद्वहन्ति त्रिनेत्रां सिंहस्कन्धादिरूढाद्युवनमखिलं तेजसा पूरयन्ति ध्याये दुर्गादेव्यां चिरपरिवृतं सेवितं सिद्धिकामिः। ओं ऋषिर्वाच शक्रादयः सुरगणा नियतेति वीर्ये तस्मिन् दुरात्मनि सुरारी बले च दिव्या तां तुष्टुः प्रणति नम्रशिरोधरासं भाग्भिः प्रवर्षपुलकोद्गमचारुदया दिव्यायाज ततमिदं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्या भक्त्या नतास्मभिदधातु शुभानि शानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहरश्च नैव वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभवयस्य मतिं करोतु
जा श्री स्वयं सुकृतिना भुवनेश्वरलक्ष्मी पापात्मनां कृतधिया हृदयेषु बुद्धि श्रद्धा सतां क्रोजन प्रवस्य लज्जा तां त्वां नता स्म पालय देवी विश्वं किं वर्णयाम तव रूपमचिन्तमेतत् किं चादिवीर्यमसुरख्यकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषे न ज्ञायसे हरिहरादिविरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत भव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिपयाति सकलेषु मखेषु देवी स्वासि वै पितृगणस्य च तृप्तिहेतु रुचार्जसे त्वमत एव जनैः सदा च जा मुक्तिहेतुरविचिन्त्य महाव्रता त्वं मभ्यससे सुनियतेन्द्रियदत्तसारैः मोक्षार्थिभिः मुनिभिः रसमस्तदोषैः विद्यासी सा भगवती परमा हि देवी शब्दात्मिका सुविमल जगुषा निधान मुद्गिरथम्य पदपाठपताञ्च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासी देवी विदिता शास्त्रसारा दुर्गासी दुर्गभवसागर नौरसंगा श्रीकैटवारी हृदयैककृतादिवासा गौरी त्वमेव शशि मौळीकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारी कनकोत्तमकान्तिकान्तम् अत्यद्भुतं पौहृतमातरुषा तथापि भक्तं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराळ मुद्यश्च शाङ्खसदृतश्च विजन्न सद्यः प्राणान्मोच महिष ततस्तदतीव चित्रं यज्जीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि भवती कुलानि विज्ञात मेतदधुनैव तदस्तमेत नीतबलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां शशांसि न शीधरि धर्मवर्गाः धन्यास्त एव निवृत्तात्मजभृत्युदारा येषां सदा व्युदयदा भवति प्रसन्ना धर्माणि देवी सकलानि सदैव कर्मा नित्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकोत्रयेऽपि प्रदाननु देवी तेन दुर्गे स्मृता रसिभीतिमशेषु सन्तोः स्वस्ति स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणीं कातुधन्या सर्वोपकारकरणाय सदाग्रचित्ता एभिर्हते जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पावं सङ्ग्रामं मृत्युमधिगम्य दिवं प्रयान्तु मत्वेदि नूनमयितान् विनिहन्सि देवी दृष्टैव किं न भवति प्रकरोति भस्म सर्वासुरानरीषुजत परिणोषि शस्त्रं लोकान् प्रयान्तु रिपोऽपि हि शस्त्रपूता यतथं मतिर्भवति तेष्वपि तेत्विसाध्वी खड्ग प्रभानिकर विस्फुरणै ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां जन्नागता विलयमं सुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतद् दुर्वृत्तवृत्तसमनं तव देवी शीलम् रूपं तथे तदविचिन्त्यमतुल्यमन्ये वीर्यं च हन्तृ पराक्रमाणं वैरीष्वपि प्रकटितैव दया त्वेत्थं केनोपमा भवतु तस्य पराक्रमस्य रूपं च शत्रुभयकार्य तिहारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वज्जैव देवी वरदे भुवनत्रयेऽपि त्रैलोक्यमेतत्मखिलं रिपुनाशनेन त्रातं त्वयं समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकं मुन्मदसुरारि भवं नमस्ते शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके घण्टासुनेन पाहि चापज्यानि सुनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मा शूलस्य उत्तरास्यान्ततेश्वरी सौम्यानि जानि रूपाणि त्रैलोक्ये विचरन्ति ते जानि चात्यर्थघोराणि ते रक्ष्यास्मा तथा भुवं
खड्गशूलगदादीनि यानि शस्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋजुर्वाच एवं स्तुता सुरेर्दिव्यै कुसुमै नन्दनोद्भवै अर्जिता जगदां गात्री तथा गन्धानुलेपनैः भगत्या समस्तैः स्थिरसि दिव्यै धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच बृहदान्त्रसा सर्वे जदस्मत्तो विवाञ्छितं देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते जदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि परो देयं त्वयास्माकं महेश्वरी संस्मृता त्वं न हिंस्यताः परमापदः तस्य मत्याः स्तवैरेदिस्तं स्वस्यत्यमलानने तस्य वित्त दिवीर्भवै धनधारादिसम्पदां हृदये स्मत्प्रसन्नात्वं भवेदाः सर्वदाम्बिके दृष्टिर्वाच इति प्रसादिता देवी जगतोऽर्थे तथात्मनः तथैत्युक्त्वा भद्रकाली बहुवान्तहिता नृप इत्येतत्पतितं भूप सम्भूता सा तथा पुरा देवी देव शरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरीदेहात् सा समुद्भूता तथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणीं तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ओं मार्कण्डपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीजगदम्बार्पणमस्तु।